ओम नमो भगवते रुद्राय नमस्ते रुद्रमन्यवतो तैषवे नमः नमस्ते अस्तु धन्वने बाहुभ्यामुतते नमः या तैषः शिवतमा शिवं बभूवते धनुः शिवा शरव्या या तव तया नो रुद्रमृडया या ते रुद्रशिवा तनूरघोरा पापकाशिनी तया नस्तनुवाशन्तमया गिरिशन्ता विचाकसीः यामिषं गिरिशन्तास्ते बिभर्षस्तवे शिवाङ्गिरित्ततां कुरु मायुगंसि पुरुषं जगतो शिवेन वचसा त्वा गिरिशाच्चावदामसि यथा नः सर्वमिज्जगदयक्ष्मगो सुमना असतो अद्य वोचतति भक्ता प्रथमो दैव्योऽभिषकम् अयेगुश्च सर्वाञ्जम्भयन् सर्वाश्च यातु धान्यः असौ यस्ताम्रो अरुण उत बभ्रस्सु मङ्गलः ये चेमागो रुद्राभितो दिक्षु स्थिताः सहस्रशो वैशाखो हेडैमे असौ यो वसर्पति नीलग्रीवो विलोहितः उतैनं गोप अदृशन्नदृशन्नुदहार्यः उतैनं विश्वाभूतानि स दृष्टो मृडयात्नः नमो अस्तु नीलग्रीवाय सहस्राक्षाय मेढुषे अथो ये अस्य सत्त्वानो हन्तेभ्यो करन्नमः प्रमुञ्च धन्वनस्त्वमुभयोरार्त्रियोर्जाम् याश्च ते अस्थैषवः पराता भगवो वपा अवतत्यदनुस्तवो सहस्राक्षशते शुदे निशीर्निशिल्यानां मुखासिवो नः सुमना भवा विद्यन्तनुः कपर्दिनो विशल्यो बाणवागो मुताम् अनेशन्नः शेषव आभुरस्य निषङ्गतिः याते हेतिर्मेढुष्टमहस्ते बभूवते धनुः तयास्मान् विश्वतस्त्वमयक्ष्मया परिभुजा नमस्ते अस्त्वायुधाय नाथताय दृष्टवे उभाभ्यामुतते नमो बाहुभ्यां तव धन्वने परिते धन्वनो एतिरस्मान् वृणक्तो विश्वतः अथो यैष विस्तवारे अस्मिन्निदेहितं